सम्भाषणसन्देशसंस्कृतमासपत्रिकायां प्रकाशितानां बालकथानां ध्वनिप्रसारणम् इदं बालमोदिनी इति। राजा बृहद्रथः मगधदेशस्य सम्राट्। पुष्यमित्रः तस्य सेनापतिः। सामान्ये कुले जातः अपि सः स्वस्य शौर्येण कौशलेन च सेनापतिपदं प्राप्तवान् आसीत्। ग्रीक् सैन्येन सिन्धुनदम् अतिक्रम्य आगत्य विदिशा विदर्भादयः स्वायत्तीकृताः आसन्। विदेशीयं सैन्यं न प्रतिप्रेषितं चेत् मगधसाम्राज्यस्य भारतदेशस्य च महती हानिः स्यात् इति पुष्यमित्रस्य कथनम्। किन्तु राजा बृहद्रथः एतं विचारं न अङ्गीकरोति। अस्माकं सैन्यशक्तिः तावती नास्ति, युद्धात् प्राणहानिः अपि। विद्यमानं सैन्यं नाशितं चेत् अग्रे कष्टं भवेत् इति तस्य कथनम्। सीमाप्रदेशेषु स्थितानां बौद्धमठानां प्रमुखान् मतप्रचाराय साहाय्यं करिष्यते इत्यादीनाम् आमिषाणां प्रदर्शनेन वशीकृत्य बौद्धमठेषु शस्त्रसज्जान् सैनिकान् स्थापितवान् ग्रीक् सैन्यप्रमुखः मिनान्दरः। सीमाप्रदेशे बहुत्र एतादृशं देशविरोधि कृत्यं प्रवर्तमानम् अस्ति इति वार्ता गुप्तचराणां द्वारा प्राप्ता पुष्यमित्रेण। अपायः सन्निहितः अस्ति इति अवगतवान् सः मठेषु गुप्ततया स्थितानां शत्रुसैनिकानां नाशाय राज्ञः अनुमतिं याचितवान्। किन्तु राजा बृहद्रथः एतत् न अन्वमन्यत। यदि एतदर्थं प्रयासः क्रियेत तर्हि धार्मिकस्थानानां हानिः भवेत्, अतः ताटस्थ्यनीतिः अनुसरणीया इति अवदत् राजा। पुष्यमित्रः परिस्थितेः गाम्भीर्यम् अवगमयितुं प्रयासं कृतवान्, किन्तु राज्ञा एतत् कार्याचरणं न अङ्गीकृतमेव। पुष्यमित्रः चिन्ताक्रान्तः अभवत्। राज्ञः आदेशः पालनीयः उत देशस्य हितं साधनीयम् इति प्रश्नः तम् अबाधत। अन्ते सः देशस्य हितमेव मुख्यं मन्यमानः राजविरोधम् अपि उपेक्ष्य शत्रुदलीयानां निग्रहाय उद्युक्तः अभवत्। मठेषु निलीय स्थिताः शत्रुसैनिकाः तेन मारिताः। एतस्याः योजनायाः नेतृत्वम् ऊढवान् शत्रुगणनेता अपि संहृतः। एवं सीमाप्रदेशस्य दृढां रक्षणव्यवस्थां विधाय पुष्यमित्रः राजधानीं प्रति प्रस्थितः। स्वस्य अनुमतिम् अप्राप्य एव सेनाकार्याचरणं कृतवतः पुष्यमित्रस्य विषये राजा बृहद्रथः क्रुद्धः। सः स्वयं नेतृत्वं वहन् सैन्येन सह प्रस्थितवान् पुष्यमित्रस्य निग्रहाय। पुष्यमित्रः एतस्मात् न भीतः। सः धैर्येण युद्धम् अकरोत्। एतस्मिन् युद्धे बृहद्रथः पराजयं प्राप्तवान्। रणरङ्गे एव प्राणान् अत्यजत् च। एतदनन्तरं पुष्यमित्रः एव राजा जातः। ये मगधसाम्राज्यस्य आधीन्यं परित्यज्य स्वतन्त्रराजत्वं प्राप्तवन्तः आसन्, तान् सर्वान् वशीकृत्य पुष्यमित्रः मगधसाम्राज्यं विशालीकृतवान्, शक्तिं वर्धितवान् च। ततः स्वस्य पौत्रस्य साहाय्येन तेन ग्रीकाः पराजिताः। एवं विदेशीयान् भारतात् उच्चाटितवान् पुष्यमित्रः शुङ्गवंशस्य प्रवर्तकः। शुङ्गवंशीयाः बहवः राजानः उत्तमेन शासनेन मगधसाम्राज्यस्य भारतदेशस्य च कीर्तिं वर्धितवन्तः। पुष्यमित्रस्य कथा कालिदासेन विरचिते मालविकाग्निमित्रे उपवर्णिता अस्ति।